अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीये अध्याये क्रमप्राप्तः दशमः श्लोकः। तस्य आचार्याणां गीताभाष्यं तदनु तात्पर्यचन्द्रिकायाः आदौ पारायणम्। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये सीदमानमिदं वचः स्थापयित्वा रथोत्तमम् इत्यपि एकः पाठः अस्ति। एवं देहात्मनोः याथात्म्यज्ञाननिमित्त शोकाविष्टं देहातिरिक्त आत्मज्ञाननिमित्तं च धर्मं भाषमाणं परस्परविरुद्धगुणान्वितम् उभयोः सेनयोः युद्धाय उद्युक्तयोः मध्ये अकस्मान्निरुद्योगं पार्थम् अवलोक्य परमपुरुषः प्रहसन् इव इदमुवाच। परिहासवाक्यं वदन्निव आत्मपरमात्मयाथात्म्य तत्प्राप्त्युपायभूत कर्मयोग ज्ञानयोग भक्तियोग गोचरं न त्वेवाहं जातु नासन् इत्यारभ्य अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इत्येतदन्तं वचनमुवाच इत्यर्थः। तत्र तात्पर्यचन्द्रिका परिहासयोग्यत्वाय तमिति परामृष्टमाह एवमित्यादिना। एवं देहात्मनोः याथात्म्यज्ञाननिमित्तशोकाविष्टं देहातिरिक्त आत्मज्ञाननिमित्तं च धर्मं भाषमाणं परस्परविरुद्धगुणान्वितम् उभयोः सेनयोः युद्धाय उद्युक्तयोर्मध्ये अकस्मान्निरुद्योगं पार्थमवलोक्य परमपुरुषः प्रहसन्निव इदमुवाच। सीदमान् उभयोः इत्यनेन सूचितमुक्तं युद्धयोः उद्युक्तयोः इति। एतेन उपदेश लाभोऽपि व्यञ्जितः। सीदमानमित्यनेन निरुद्योगत्वं फलितम्। सीदमानमिदं वचः युद्धनिवृत्त्यनर्हावस्थाज्ञापकेन मध्ये इत्यनेन अभिप्रेतमाह सेनयोरुभयोर्मध्ये अकस्मादिति अकस्मान्निरुद्योगम् अधर्मादिः पराजयादिर्वा युद्धनिवृत्तेः सम्यग् हेतुः अत्र नास्ति। सम्यक् हेतुः अहेतुकोपक्रान्तत्यागे तु परिहास्यत्वम् इति भावः। अत्र हृषीकेशत्वोक्तिफलितं वक्ष्यमाणशास्त्रप्रामाण्याद्युपयुक्तं वक्तुः पुरुषस्य सर्ववैलक्षण्यं परमपुरुषः इति दर्शितम्। तत्र परमपुरुषः प्रहसन्निदमुवाच प्रहसन्निव इदमुवाच इति। यद्यप्यसौ हृषीकेशत्व
हृषीकेशत्वात् पार्थस्य हृषीकादिकं सर्वं संकल्पमात्रेण नियम्य भूभारावतरणाय प्रेरयितुं शक्तः तथापि जगदुपकृतिमर्त्यतया पार्थ तदितर आत्मसाधारण पुरुषार्थोपाय शास्त्रोपदेशद्वारा प्रवर्तयतीति भावः। यद्वा धीरमर्जुनं हृषीकेशतया स्वयं प्रक्षोभ्य प्रहसन्निव जगदुपकाराय शास्त्रमुवाच इत्यर्थः इति। संबंध विशेषात् समनन्तरवाक्यपर्यालोचनया च परिहासार्थत्वौचित्यात् प्रहासस्य पार्थकर्मकत्वमुक्तम्। यद्वा प्रपन्नस्य दोषनिरीक्षणेन परिहासाभावं परिहासासंभवं शिष्यं प्रति अध्यात्मोपदेशे परिहासमात्रानुपयोगं च अभिप्रेत्य पार्थशब्दः। अतः प्रहसन्निवेत्यनेन फलितं सारसत्वं सरसत्वं सुग्रहत्वं निखिलनिगमान्तगह्वरनिलीनस्य महतः अर्थजातस्य अनायासभाषमाणम् इदं शब्दस्य वक्ष्यमाण समस्त भगवद्वाक्यविषयत्वम् इंगितेनापि विवक्षित सूचनं च दर्शयति परिहासेत्यादिना। परिहासवाक्यं वदन्निव आत्म परमात्म याथात्म्य तत्प्राप्त्युपाय भूत कर्मयोग ज्ञानयोग भक्तियोग गोचरम्। अशोच्यान् अन्वशोचस्त्वम् अशोच्यान् इति श्लोकस्यापि उपदेशार्थावधानापादानार्थ परिहासच्छायतया शास्त्रावतरणमात्रत्वेन साक्षात् शास्त्रत्वाभावात् नत्वेवाहम् इत्यारभ्येत्युक्तम्। यद्वा अत्र अशोच्याद् इति श्लोकः प्रहसन्निवेत्यस्य विषयः। नत्वेवाहम् इत्यादिकम् इदं शब्दार्थः। प्रहसन्निव भारतासेनयोरुभयोर्मध्ये सीदमानम् इदं वचः। तत्र इदं शब्दार्थः। इदं नाम नत्वेवाहम् इत्यादि वाक्यम् आरभ्य अन्त्यपर्यन्तम् उवाच इत्यर्थः। अत्र माशुचः इत्येतदन्तं भक्तियोगगोचरम् इति निर्देशः। सर्वसाधकस्यापि चरमश्लोकोक्तप्रपदनस्य प्रकृतान्वयेन भक्तिविरोधिनिवर्तकतया उदाहरिष्यमाणत्वात्। अग्रे 11 श्लोकः अशोच्यान् अन्वशोचस्त्वम्। तमुवाच तम् अर्जुनम् उवाच कः ऋषिकेशः उवाच प्रहसन्निव ऋषिकेशः इदं वाक्यं सेनयोः उभयोः मध्ये हे भारत इति संबोधनपुरस्सरम् उवाच। अतः मूलपङ्क्तेः तु बोधः भवत्येव। तत्र भाष्यकाराः स्पष्टयन्ति। हे भारत इति सम्बोधनानन्तरं किमर्थं तम् इति शब्दः? हे भारत इति सः वदति खलु। हे भारत इति ऋषिकेशः अर्जुनं प्रति वदति। हे ऋषिकेशः तं हे भारत इति सम्बोध्य उवाच इत्यर्थः।
यतोहि एतस्य वाक्यस्य एतद्वाक्यं तु अनुवादवाक्यं सः सञ्जयः अनुवदति खलु अतः इदं वचः उवाच अस्य भाष्यं तत्र एतस्य मनसि सन्देहस्य कारणं देहात्मभावेन युद्धे एतस्य कथमपि प्रेरणा देहात्मभाव ज्ञानं यद्वर्तते तत् कथमपि एतस्मात् दूरं कृत्वा उपपादयामः चेत् स्वतः एव युद्धे प्रवृत्तो भवति। अतः किं कर्तव्यम्? आत्मविषयक याथात्म्यज्ञानम् उपदेष्टव्यम्। यद्यपि एषः देहात्मभावेनैव संदिग्धः, देहे आत्मभावः आगतः, अतः बन्धुस्नेहेन एषः मूढो भूत्वा एतैः सह कथं युद्धं करिष्यामि इति अस्थाने स्नेहकारुण्यात् सः युद्धात् विरतो भवितुमिच्छति। मूलं तु देहात्मभावज्ञानमेव, देहे आत्मबुद्धिः, अतः आत्मीयाः देहसम्बन्धिनः इत्येवं रूपेण भावः। आत्मविषयक यथार्थज्ञानं कर्तव्यमिति चेत् बोधनीयं। तदानीमेव एषः अयं देहः न आत्मा, आत्मा तु एतेन प्रकृति पाञ्चभौतिकपदार्थेन प्राकृतिकपदार्थेन सर्वथा भिन्नः इत्येवं रूपेण अवगच्छति चेत् अनन्तरं एते सर्वेपि बन्धवः आत्मीयाः न भवन्ति। एते सम्बन्धिनः सर्वेपि देहसम्बन्धिनः आत्मसम्बन्धिनः न भवन्ति। अतः आत्मविषयक यथार्थज्ञानं भवति चेत् बन्धुस्नेहेन समुत्पन्नः मोहः प्रणष्टो भवति। अस्य जिज्ञासापि आत्मविषयक यथार्थज्ञान विषये एव वर्तते। अतः अहं संदिग्धः सन् त्वदीय शरणवरणं गतः अस्मि, मां शाधि, मां रक्षस्व इत्येवं रूपेण एषः परमपुरुषसन्निधौ शरणागतः भवति। अतः तत्सर्वम् आलोक्य आचार्याः उपपादयन्ति देहात्मनोः याथात्म्यज्ञाननिमित्तशोकाविष्टम्। देहात्मनोः याथात्म्यज्ञाननिमित्तम् इदम् अयं शोकः। याथात्म्यज्ञानम् आगच्छति चेत् अयं शोकः प्रनष्टो भवति। याथात्म्य अज्ञाननिमित्तम् इदम् अयं शोकः। यत् शोकेन अयम् आविष्टः तद्विषयक याथात्म्यज्ञान अज्ञानेन, याथात्म्य अज्ञानेन, यथार्थ अज्ञानेन, यत् याथात्म्य अज्ञाननिमित्तेन निमित्तः अयं शोकः, तादृशशोकेन आविष्टः अयम् अर्जुनः। तादृशम् अर्जुनम् एनं देहातिरिक्त आत्मज्ञाननिमित्तं च धर्मं भाषमाणम्। उपपादनवेलायां तु धर्मम् उपपादयति। किमयं धर्मः? एतेषां हननम् इति पृच्छति। के समुपागताः एते भीष्मद्रोणादयः सर्वेपि, आचार्यप्रवराः इमे सर्वेपि। येभिः सह युद्धं करोमि
मदीयशस्त्रेण ते आघातिताः भवन्ति, केवलम् आघातिताः इत्येव न, प्राणवियोगश्च भवति, तर्हि आचार्याणां मरणं प्रति अहं स्वतः कारणं भवामि चेत्, वयं कारणीभूताः भवामः चेत् पाण्डवाः, अस्मत्परस्तात् आचार्यादीनां मरणोत्तरम् अस्य राज्यस्य भोगः कथं शक्यः इति खलु एषः पृच्छति। तदानीं धर्म उपपादनवेलायाम् अयं कथं धर्मः इति उपपादनवेलायाम् एतन्मनसि आत्मविषयकयाथार्थ्यज्ञानं वर्तते इति भाति। देहातिरिक्त आत्मज्ञाननिमित्तं धर्मं भाषते। अयम् आत्मा कः तर्हि? अयम् आत्मा कः तर्हि? यदि अयम् आत्मा येभिः सर्वैः सह सम्बद्धः, तर्हि अनेन आत्मना सुख अनुभवः इत्याकारकः एतैर्विना कथं भवितुमर्हति? अतः भाषते धर्मं, परन्तु वृत्तिः ज्ञायते देहविषयक आत्मज्ञानेन वर्तते। देह अतिरिक्त आत्मज्ञानेन धर्मभाषणं, देहात्मज्ञानेन यत् प्रीतिः प्रवृत्तिः क्रियाविशेषः न करोमि इत्येवं रूपेण, युद्धं न करोमि, येभिः सह न करोमि, एते बन्धवः इति तत्र देहात्मभावेन उपपादनम्। एवं विरुद्धभावः यदि एतस्मिन् एकस्मिन् भवति, तदानीम् एकः भावः कथमपि नाम यत्र संशयः आगतः तत्र कोटिद्वयं भवति। एका कोटिः कथमपि निस्सारणीया, तदानीमेव संशयनिवृत्तिः भवति। अतः धर्मञ्च भाषमाणं परस्परविरुद्धगुणान्वितम् इत्येवं रूपेण उपपादयन्ति। भाषते धर्मं, क्रियायां तु धर्मविरुद्ध यत् बन्धुस्नेहेन क्रियमाणा क्रियाविशेषः, युद्धं न करोमि इति तूष्णीं भावः। अतः परस्परविरुद्धगुणान्वितं येनं गुणान्वितम् उभयोः सेनयोः युद्धाय उद्युक्तयोः मध्ये स्थापया इति वदति। तदपि एतस्मिन् समये अत्र प्रायः सर्वेषां कृते प्रहासः एव भवति, प्रकर्षेण हासः, नाम हास्यास्पदस्थित्या तत्र हासः भवति। आगतवान् युद्धार्थं वीराधिवीरः धीरः, युद्धः आरब्धव्यः, शङ्खध्मानमपि अभूत्। इदानीं सेनयोरुभयोर्मध्ये रथं स्थापय इति वदति चेत् कस्य कृते प्रहासनिमित्तहासः नायाति? सर्वेऽपि हसन्त्येव। एवं एषः श्रीकृष्णः अपि प्रहसन्निव इदमुवाच। सेनयोरुभयोर्मध्ये अकस्मान्निरुद्योगम्, आकस्मिकरूपेण मध्ये संस्थाप्य अहं युद्धे उद्युक्तः न भवामि इति युद्धविषयक निरुद्योगः
निर्गतः उद्योगः यस्मात् प्रवृत्तिः सः निरुद्योगः। न करोमि इत्येवं रूपेण तस्य परित्यागः युद्धस्य। एतादृशं ये तस्य निरुद्योगं पार्थम् उद्योगरहितं पार्थं युद्धोद्योगरहितं पार्थम् आलोक्य कहा सः ऋषिकेशः। ऋषिकेशः कहा सः परमपुरुषः। सर्वेषां समेषां इन्द्रियाणां नियन्ता नियमनकर्ता सः परमपुरुषः। प्रहसन्निव इदमुवाच। प्रहसन्निव इदमुवाच इति मूलपङ्क्तिः अस्ति खलु। प्रहसन् इति तस्य व्याख्यानं करोति परिहासवाक्यं वदन्निव। परिहासेन यदा वयं हसन्तः वदामः तद्वत् हासपूर्णं वचः परमपुरुषस्य श्रीकृष्णस्य मुखारविन्दात् निर्गलति। किमिति आत्मयाथात्म्यप्राप्त्युपायभूत कर्मयोग ज्ञानयोग भक्तियोग गोचरम् वचनम् उवाच। परिहासवाक्यं वदन्निव वचनमुवाच। इदं वचनमुवाच। इदं गीतावचनं कस्मादारभ्य कयत्पर्यन्तं न त्वेवाहम् इत्यारभ्य सर्वधर्मान् परित्यज्य इत्याकारक अन्तिमश्लोकपर्यन्तमपि उवाच। इदम् उवाच। किमर्थम् इदम् उवाच कीदृशम् इदम् उवाच इति चेत् एतस्मिन् न त्वेवाहम् इत्यारभ्य सर्वधर्मान् इत्यन्तपर्यन्ते शास्त्रे गीतावाक्ये किमस्ति इति चेत् अयं परमपुरुषः योगगोचरः। योगगोचरं तम् उवाच। कं परमपुरुषं कीदृशयोगगोचरं भक्तियोगगोचरं। केवलभक्तियोगः न ज्ञानयोग कर्मयोग समलङ्कृत भक्तियोगः। तदपि किमर्थं चेत् आत्मविषयक यथार्थज्ञानप्राप्त्यर्थम्। आत्मविषयक यथार्थज्ञानप्राप्ति उपायरूपेण ज्ञानयोग कर्मयोग भक्तियोग गोचरं तं परमपुरुषं तत्स्वरूपम् आत्मस्वरूपं परमात्मस्वरूपम् उवाच। आत्मयाथात्म्य आत्मपरमात्मयाथात्म्य तत्प्राप्त्युपायभूतकर्मयोग ज्ञानयोग भक्तियोग। आत्मविषयक यथार्थज्ञानं परमात्मविषयक यथार्थज्ञानं तदुभयमायाति चेदेव इदं सेत्स्यति। अतः तत्कृते उपायरूपेण ज्ञानयोग भक्तियोग कर्मयोगः अत्र उपपादितः। अतः स्पष्टयन्ति ज्ञानयोग कर्मयोग भक्तियोग गोचरं तं परमपुरुषम् एषः उवाच। नाम तत्स्वरूपं स्वस्वरूपम् आत्मस्वरूपं जीवात्मस्वरूपम् अचिद्रूप प्रपञ्चस्वरूपञ्च सः एतस्मिन् गीताशास्त्रे न त्वेवाहम् इत्यारभ्य सर्वधर्मान् इत्येतावत्पर्यन्तेषु श्लोकेषु पर्यन्तेभ्यः श्लोकेभ्यः उवाच। तदत्र अग्रे तात्पर्यचन्द्रिका
आरम्भस्य उपोद्घातभागं पश्यामः। तत्र परिहासयोग्यत्वाय तमिति परामृष्टमाह एवमित्यादिना। तमुवाच इत्यस्ति खलु, तत्र तमित्यने तमुवाच, तम् अर्जुनम् उवाच। कः? ऋषिकेशः उवाच। सः कीदृशः इदानीं? परिहासयोग्यः। परिहासयोग्यत्वाय योग्यता तस्मिन् वर्तते इति विनिश्चित्य तमुवाच इति वदति। इति तं परामृश्य तद्विषये उच्यते। किमिति? परिहासवाक्यं वदन्यो उवाच इति। कस्मादारभ्य कियत्पर्यन्तं? न त्वेवाहम् इत्यारभ्य सर्वधर्मान् परित्यज्य इत्येतावदन्तं शास्त्रम्। तदपि उभयोरित्यनेन सूचितमुक्तं युद्धाय उद्युक्तयोः इति। उभयोः सेनयोः मध्ये अस्य व्याख्यानं कुर्वन्ति। युद्धाय उद्युक्तयोः उभयोः सेनयोः मध्ये। सेनाद्वयमपि तूष्णीं वितिष्ठमानं न। युद्धाय उद्युक्तं, युद्धमारब्धुं सिद्धम् इत्येवं रूपेण आसीत्। तादृशं सैन्यद्वयमिदम्। अतः तत् स्पष्टयति। युद्धाय उद्युक्तयोः इति। मध्ये अकस्मान्निरुद्योगात्। युद्धाय उद्युक्तयोः इति एतेन उपदेशावसरलाभोऽपि व्यञ्जितः। युद्धाय उद्युक्तयोः तयोः द्वयोः मध्ये नाम सैन्ययोः मध्ये इदमुवाच इत्यस्ति। तर्हि तेन किं ज्ञायते इति चेत् उपदेश अवसरः स एव समयः। कः? युद्धोद्योगसमयः एव तत्र समयः। स च अवसरः युद्धोद्योगसमयः अवसरः अपि अनेन व्यञ्जितः युद्धाय उद्युक्तयोः इति कथनेन इत्यर्थः। सीदमानम् इत्यनेन निरुद्योगं फलितम्। इदं वचः तत्र वक्ति, कं वक्ति? तं वक्ति। तं कीदृशमिति चेत् सीदमानम् इत्यर्थः। सीदमानमिति चेत् सर्वथा दुःखे संलग्नम् इत्यर्थः। दुःखितं तम् इत्यर्थः। दुःखितः युद्धं कर्तुं न प्रभवति। किमपि कर्तुं न प्रभवति इति चेत् युद्धं कर्तुं कथं वा स्यात्? अतः तत्र स्पष्टयति। सीदमानम् इत्यनेन निरुद्योगं फलितम् इति। कस्मात् निरुद्योगः? युद्धात् निरुद्योगः। यद्यपि श्लोके युद्धात् निरुद्योगः नोक्तः खलु इति चेत् सीदमानम् इति वचनेनैव युद्धात् निरुद्युक्त प्रति आगतः, युद्धात् निवृत्तः इति स्फुटं ज्ञायते। अतः तत्फलितं तेन इत्यर्थः। युद्धनिवृत्त्यनर्हावस्था ज्ञापकेन मध्ये इत्यनेन अभिप्रेतमः। वस्तुतः अयं समयः युद्धनिवृत्तिसमयः नास्ति। युद्धार्थमागत्य शङ्खद्मानं स्वयमपि कृत्वा अन्यैरपि कारयित्वा तेषां पक्षतः सेनशङ्खद्मानम् अभूत्, उभयतः अभूत्।
इदानीं तूष्णीं तिष्ठति चेत् तत्तु सर्वथा अस्थाने एव क्रियमाणमिदम् तत् स्पष्टयति यत्र अस्मादिति कथयति। युद्धनिवृत्त्यनर्हावस्था ज्ञापकेन मध्ये स्थापयित्वा सेनयोरुभयोर्मध्ये इत्यस्ति खलु अतः मध्ये इत्यनेन अभिप्रेतमाः अकस्मात् इति भाष्यकारः वदन्ति खलु अकस्मात् निरुद्योगम् इति आकस्मिकः यन्निरुद्योगः अत्र आगतवान् आगत्य आलोकितवान् आलोकयति चेत् मनसि एव अधैर्यम् आगच्छति एतादृशसन्दर्भे मया एतत् कर्तव्यं वा इति धृतिः अपगच्छति कर्तुं न प्रभवति इन्द्रियादिकं निखिलमपि क्षीणं भवति नाम शक्तिहीनं भवति अतः अहं तत्कार्यं कर्तुं न प्रभवामि इत्येवं रूपेणैव स्फुटम् उपपादयति तद्वत् अनेनापि अर्जुनेन उपपादितमिदं वचः इत्यर्थः न करोमि न युद्धं करोमि इत्येवं रूपेण तदानीमेव एषः प्रश्न प्रतिवचनरूपः उत्तरविशेषः समायाति मध्ये इत्यनेन अभिप्रेतमाः अकस्मादिति तत्र मध्ये इत्युक्तं भाष्यकारः मध्ये इत्यस्य अकस्मादिति वदन्ति आकस्मिकमिदं तत्र स्थापयानर्थम् इत्यादि कथनमपि स्थापयित्वा तत्र एषः पूर्णरूपेण त्रस्तः सन् पतितो भवति युद्धं न करोमि इत्येवं रूपेण प्रतिज्ञामपि करोति तादृश अवसरे इति वदति खलु सः अवसरः सीदमान अवसरः दुःखावसरः इत्यर्थः अधर्मादिः पराजयादिर्वा युद्धनिवृत्तेः सम्यग् हेतुरत्र नास्ति अधर्मादिः पराजयादिर्वा युद्धनिवृत्तेः सम्यग् हेतुः अत्र नास्ति अत्र अधर्मो अस्ति चेत् युद्धनिवृत्तिः योग्या अत्र पराजयो भवति चेत् तदानीं वा पूर्वमेव युद्धान्निवृत्तो भवति चेत् तदुभयमपि योग्यं परन्तु अत्र जानात्येव स्वयं श्रीकृष्णः मत्पक्षे वर्तते अतः पराजयो न भवति इति जानात्येव अयम् अत्र धर्मः वर्तते इत्यपि यतोहि एते बान्धवाः कुलीनाः एतेषां कृते स्नानपानादिषु अव्यवस्था न भवेत् अतः एतत् सर्वम् आयोजितम् परन्तु एषः युद्धात् निवृत्तो भवति परन्तु तत्कृते योग्यः हेतुः नास्ति सम्यग् हेतुरत्र नास्ति अहेतुकोपक्रान्तत्यागे तु परिहास्यत्वं हेतुरेव नास्ति तथापि तस्य युद्धस्य आरम्भं परित्यजति तदानीं तु परिहासमेव भवेत् लोकेपि एवमेव खलु यत्र वस्तुतः न कर्तव्यं तत्र करोति चेत् परिहासः एव यत्र कर्तव्यं तत्र न करोति तदानीमपि परिहासः अतः स्पष्टयति परिहासमूलरूपेण इदं वचनम् उपपादयति इत्यर्थः
पराजयादिर्वा युद्धनिवृत्तेः सम्यक् हेतुर्नास्ति अहेतुकोपक्रान्तत्यागे तु परिहास्यत्वमिति भावः अत्र ऋषिकेशत्वोक्तिफलितं वक्ष्यमाणशास्त्रप्रामाण्याद्युपयुक्तं वक्तुः पुरुषस्य सर्ववैलक्षण्यं परमपुरुष इति निर्दिष्टम् अत्र इत्यारभ्य अग्रिमे वर्गे आलोकयामः।